On this auspicious occasion of Shankara Jayanti, I dedicate the holy chant of Saundarya Lahari. Dhyanam bhumau skalitapaadaram bhumirevavalambanam tvayi jata अपराधानां त्वमेव शरणं शिवे लौहित्यनिर्जितजपा कुसुमानुरागं पाशाङ्कुशौ धनुरिषूनपि धारयन्ति ताम्रेक्षणम् अरुणमाल्य विशेषभूषां ताम्बूलपूरितमुखीं त्रिपुरां नमामि. फस्ट श्लोक. शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति. सेकंड श्लोकम. तनीयां सम्पांसुं तव चरण पंकेरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकान् विकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरसंशुद्ध्यैनं भजति बसितो दूलनविधिम्. स्वस्ति. नमामि भगवत्पादशङ्करं लोकशङ्करम्.